Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yogaha, shlokas 13 and 14. Dehinosmin yatha dehe kaumaram yauvanam jara tatha dehantara praptihi dhirastatra namuhyati matra sparshastu kaunteya शीतोष्ण सुख दुःखदाः आगमा पायिनो नित्याः तांस्थितिक्षस्व भारत। देहिनोऽस्मिन् यथा देहे देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः शीतोष्ण सुखदुःखदाः आगमापायिनो नित्याः आगमापायिनो नित्याः तांस्तितिक्षस्व भारत तांस्तितिक्षस्व भारत। हरिः ओम्।